रुद्राष्टाध्यायी सप्तमो अध्यायः। ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जग्नेन कल्पन्ताम्। प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चितं च म आदितं च मे वाक् च मे वनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जग्नेन कल्पन्ताम्। ओजश्च मे सहश्च मे आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परुङ्मुखी च मे शरीराणि च मे आयुश्च मे जरा च मे जग्नेन कल्पन्ताम्। ज्येष्ठयं च मे आधिपत्यं च मे मनुश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्हिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जग्नेन कल्पन्ताम्। सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिक्ष्यमाणं च मे सूक्तं च मे सुकृतं च मे जग्नेन कल्पन्ताम्। ऋतं च मे मृतं च मे यक्ष्मं च मे नाम यच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जग्नेन कल्पन्ताम्। जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे जग्नेन कल्पन्ताम्। सं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जग्नेन कल्पन्ताम्। ऊर्च मे सुहृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे क्षेत्रं च मे ओदिभद्यं च मे जग्नेन कल्पन्ताम्। रयिश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे क्षुच्च मे जग्नेन कल्पन्ताम्।